श्रीमद्भागवतम् अद एकोनविंशोऽध्यायः। मैत्रेयोवाच अदादीक्षता राजा तु हयमेध सतेन सक ब्रह्मावर्ते मनोक्षेत्रे यत्र प्राची सरस्वती तदभिप्रेत्य भगवान् कर्मातिशयमात्मनः सदकृत्नममृषे मृदो यज्ञमकोत्सवम् यत्र यज्ञपदी साक्षात् भगवान् करिरीश्वरः अन्वभूयत सर्वात्मा सर्वलोको गुरुप्रभुः अन्वितो ब्रह्म सर्वाभ्यां लोकबालैशकानुकैः उपकीयमानो गन्धर्वै मुनिभिक्षापि सरोकनैः सिद्ध्या विद्याधरा दैत्या दानवा कुक्यघातयः शुनन्दनन्द प्रमुखा पाशद प्रवरा हरेः कपिलो नारदो दत्तो योगेशासनगादयः तमन्वीयुर्भागवता ये च सत्सेवनोत्सुकाः यत्र धर्मदुःखा भूमि सर्वकामदुःखा सति दुक्ते स्माभिक्षिदानर्थान् यजमानस्य भारत ऊगो सर्वरशन्सानद्य क्षीरदत्यन्नकोरशान् धरवो भूरिवर्क्ष्मान प्राशूयन्दमधुश्च्युतः सिन्धवो रत्ननिकरान् गिरयोन्नं चतुर्विधम् उपायनम् उभाचक्रू सर्वे लोका सबालकाः इति साधुक्षजेसस्य गुरुदोषस्तु परमोदयम् अशूयन् भागवानिन्द्र प्रदिकादमचीकरत् चरमेन अश्वमेधेन यजमाने यजुष्पतिं वैन्ये यज्ञपशुं स्पर्तान् नभोवागतिरोहितः तम् अत्रेत् भगवान् ऐषत् वरमानाभिकायशा आमुक्तमिव भागण्डं जो धर्मे धर्मविभ्रमः अत्रिणा चोदितो हन्तुं मृदुपुत्रो महारथः अन्वधावत संकृत्तस्तिष्ठतिष्ठेति चाब्रवीत् तं तादृशाकृतिं वीक्ष मेने धर्मं शरीरिणम् जडिलं भस्मनाचन्नं तस्मै भानं न मुञ्जति पदानिवृतं तं भूयो हन्दवे अत्रिरचोदयत् जहीयज्ञहानं दात महेन्द्रं विबुधातमम् एवं वैन्यशूदप्रोक्तः वरमानं विकायशा अन्वत्रवदभिकृतो रावणं कृत्रराडिव शोस्वं रूपं च तत्पित्वा तस्मा अन्तर्किदस्वराट् वीरस्व पशुमादाय विदुर्यज्ञं बुभेयिवान् तत्तस्य चाद्भुतं कर्म विचक्ष्य परमर्शयः नामधेयं तदुस्तस्मै विजिदाश्व इति प्रभो उपसृज्यतमस्तीव्रं जकराश्वं पुनर्हरिः चशालयूपदश्चन्नो हिरण्यरशनं विभुः अत्रिशन्दर्शयामास द्वरमानं विकायशा।